సేయరా శివ దర్శనము చేసి జ్ఞానివై వెలగరా ఓంకార రహస్యమేత తెలియుము జీవా ఓంకారమే తిరిమూర్తి లగునురా జీవా ఇందులో అగారమే బ్రహ్మమురా ఉగారమే విష్ణువగునురా మహామ్మ విష్ణు శివ సత్తుకులయ్యరా ఓం జపముసే జీవన్ ముక్తి పొందురా నారాయణ పాదగమిదం ఏ జపంతి ते शिव सायुज्य मुक्तिबाधो भवन्ति नास्ति नादा परो मन्त्रो न देव स्वात्मन परः नानुसन्धे परपूजा न जितृप्ते परं सुखं योगाभ्यासी मनश्रेष्ठम् अन्तर्त्यागी बहिर्जडः अन्तर्त्यागी बहिर्त्यागी जीवन्मुक्तस्य उच्यते विदिते चलति संसारो निश्चलं मोक्ष उच्यते तस्मात्थिदं स्वीकुर्या प्रज्ञया परया विदे चित्तमूलो विकल्पोऽयं चित्तभावेन कच्चन अस्तचित्तं समाधेहि प्रत्यक्रूपे परात्मनि शिवं सत्यं सत्यम् अद्वैतम् अद्वैतं सुखरूपं तिदियाद्वैभयं भवयज्ञं महायज्ञ ज्ञानश्लोकं देवं श्रवणन्तु कुरो पूर्वमननं तदनन्तरं निदिध्यासनमित्येद पूर्णबोधस्य कारणं दिने दिने स वेदान्तः श्रवणात् भक्तिसंयुदात् गुरुशुरुषया लप्तात् कुर्सातीति बलं भवेत् ॐ प्रत्यागानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकारो मकार तिदित्तक्षरं प्रणवं तदेतदोमिति अमुक्तवामुच्यते योगी जन्म संसारबन्धनात् ओंकारं बिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं सैव ओंकाराय नमो नमः ओंकारः सर्ववेदानां तारतत्त्वप्रकाशकः तेन चित्तसमाधानं मुमुक्षूणां प्रकाश्यते ॐ सरस्वतीन्द्रा गौरी